महाकाव्यानि। काव्यं नाम कविकर्म काव्यं। शब्दार्थौ सगुणौ अनलंकृति पुनः क्वापि काव्यं। तत् काव्यं यदि महत् भवति तत् महाकाव्यं भवति। यदि अल्पं भवति चेत् खण्डकाव्यं भवति। यदि तत् विशालं भवति चेत् न तु आकारेण विषयेन च। आकारेण विशालम् अल्पमिति न, विषयेन विशालं बृहत्तमं, तदा तत् महाकाव्यं भवति। तस्य उदाहरणं रामायणम्। आदिकाव्यं तत् महाकाव्यं। 24,000 श्लोकैः। कति काण्डानि सन्ति? 7। किन्तु सप्तमं तु वाल्मीकिना न लिखितम्। उत्तरकाण्डं तु अवाल्मीकीयं। किमर्थमित्येत् भाषा अपि नायकस्य चरितमपि श्रीरामः कः? सः भार्यां त्यजति वा? अनुरागदम्पत्योः सीतारामौ इति कथयामः। तादृश श्रीरामः गर्भिणीं सीतां एकाकिनीं कृत्वा वने त्यजति वा? तादृशः कठिनः वा श्रीरामः? यदि गन्तव्यं चेत् तया साकम् अयमपि न गच्छति वा? उत्तरकाण्डं वाल्मीकिना न लिखितम् इत्यत्र प्रमाणं किमिति चेत् रामायणस्य समीचीनः अनुवादः हिंदी भाषायां रामचरितमानसं वर्तते। रामचरितमानसं तत्र उत्तरकाण्डस्य कथा नास्ति। उत्तरकाण्डं वर्तते, केवलं काकभुषुण्डि संवादः वर्तते, न तु पट्टाभिषेक अनन्तर कथा। पट्टाभिषेक पर्यन्तमेव तुलसीदासेन रामचरितमानसे निर्णीतम्। राज्याभिषेकानन्तरं यत्किमपि अवाल्मीकीयम् उत्तरकाण्डं लभ्यते तत् रामचरितमानसे नास्ति। श्रीरामः तादृशः न। एकाकिनीं वने त्यजति वा? तादृशः न इति अवाल्मीकीयमिति सर्वैः निर्धारितं वर्तते। भाषापि अन्येषु काण्डेषु भाषा एकरूपा वर्तते। उत्तरकाण्डे भाषापि वाल्मीकीयभाषा न भवति। तत् आदिकाव्यं भवति। तावत्पर्यन्तं वेदाः सन्ति, वेदाङ्गानि सन्ति, पुराणानि सन्ति, किन्तु काव्यं नास्ति। वाल्मीकिना एव प्रप्रथमं काव्यम् आदिकाव्यं लिखितं। तत् काव्यं द्विविधं, महाकाव्यं खण्डकाव्यं। महाकाव्यं नाम समग्रं चरितं नायकस्य अथवा नायकानां वा यत्र वर्ण्यते समग्रं चरितं, संपूर्णं चरितं, संपूर्णा कथा यत्र उपलभ्यते तत् महाकाव्यं भवति। यदि अल्पैव कथा अंशरूपतया कथा उपलभ्यते चेत् तत् खण्डकाव्यं भवति। महाकाव्यमेव तेलुगु भाषायां प्रबन्धम् इति उच्यते। अस्माकं प्रबन्धानि सन्ति, मनुचरित्रम् इत्यादीनि, तानि महाकाव्यानि भवन्ति। संस्कृते महाकाव्यं, तेलुगु भाषायां प्रबन्धम्
तत्र 18 वर्णनैः भवितव्यम्। 18 वर्णनानि कथायाम् एते 18 वर्णनाः भवेयुः। तत्र वर्णनं कर्तव्यं कानि इति चेत् तत्र श्लोकत्रयं वर्तते। तत् महाकाव्य 18 लक्षण विषये नगरार्णव नगर अर्णव शैल ऋतु नगरार्णव शैल ऋतु चंद्रार्कोदय वर्णनम। चंद्रोदयं सूर्योदयं कति संजातानि नगर नगरवर्णनम् अर्णव समुद्रः शैल पर्वतः ऋतु वसंत ऋतुः ग्रीष्म ऋतुः वर्ष ऋतुः शरद ऋतुः हेमंत ऋतुः शिशिर ऋतुः इति 6 ऋतवः सन्ति। तेषु ऋतुषु मध्ये एकः ऋतुः तत्र वर्णनीयः। तथैव चंद्रोदयः सूर्योदयश्च। नगर अर्णव शैल ऋतु सूर्य चंद्र कति संजातानि 6। तदनन्तरम् उद्यान सलिलक्रीडा मधुपान रथोत्सवाः। उद्यान वर्णनम् सलिलक्रीडा जलक्रीडा मधुपानं तीर्थसेवनं तदनन्तरं रथः नाम नायिकानायकयोः संयोगः उत्सवः। उद्यान सलिलक्रीडा मधुपान रथोत्सवाः। विप्रलम्भः विवाहश्च नायकाभ्युदया अपि। विप्रलम्भः वियोगः नायिकानायकयोः वियोगः। विवाहः तयोः परिणयः। विप्रलम्भः विवाहश्च कुमारोदयवर्णनं तदनन्तरं पुत्रप्राप्तिः। विप्रलम्भः विवाहश्च कुमारोदयवर्णनं तदनन्तरं कति संजातानि? त्रयोदश। अन्ये 5। दिग्विजयः शत्रुसैन्य उपरि युद्धः। युद्धे अस्य विजयः तेषां पराभवः। सेनावर्णनं प्रयाण आजि प्रयाणं दिग्विजय आजि नाम युद्धः। तदनन्तरं नायक अभ्युदयः नायकस्य विजयप्राप्तिः इति 18 वर्णनानि यत्र भवन्ति तत् महाकाव्यमिति कथ्यते। तन्महाकाव्यमुच्यते। नगरार्णवशैलर्तु चंद्रार्कोदयवर्णनं तदनन्तरं उद्यान सलिलक्रीडा मधुपान रथोत्सवाः। विप्रलम्भो विवाहश्च कुमारोदयवर्णनं तदनन्तरं प्रयाण आजि प्रयाणादि ततः पूर्वमपि 2 वर्तते। प्रयाणादि नायकाभ्युदयाः अपि एतानि यत्र वर्ण्यन्ते तत् महाकाव्यमुच्यते। तत् महाकाव्यं भवति।
Udyana, I think that covers the forest also. ప్రయాణ నామ దిగ్విజయార్థం గమనం. కిమర్థమిత్యేతు राज्ञः సంతోషः असन्तुष्टो द्विजो नष्टः संतुष्टाश्च नृपात्मजाः अलज्जा गणिका नष्ट सलज्जास्तु कुलस्त्रियः. सुभाषित तद् नियमः. ब्राह्मणस्य सन्तोषः भवतु. स एव ब्राह्मणः यस्य किञ्चित् धनं भवति सन्तुष्टिः भवति, उन्नदानितो सन्तृप्ति. किन्तु राज्ञः न आक्रमणं नाम शत्रून् तेषां स्थानं दर्शनीयं भवति इति. असन्तुष्टो द्विजो नष्टः सन्तुष्टाश्च नृपात्मजाः. एतादृशानि महाकाव्यानि बहूनि सन्ति. सहस्राधिकान्येव संस्कृतभाषायाम्. इदानीन्तनकालेपि महाकाव्यानि लिख्यन्ते. सीताचरितमिति 10 वर्षात् पूर्वमेव लिखितं. श्रीभाष्यं विजयसारथी महोदयः अपि महाकाव्यं लिखितवान्. गंगा भागीरथीमुद्दिश्य चलति गंगा इति गंगा प्रवाहमुद्दिश्य. इदानीन्तनकालेपि महाकाव्यानि बहूनि लिखन्तः महाकवयः अस्मिन् भारतदेशे वर्तन्ते. कविता गंगा प्रवहत्येव, तस्य समाप्तिः कदा न भवति. गंगायाः प्रवाहः. महाकवयः बहवः सन्ति. ज्ञानपीठ अवार्ड अपि संस्कृतभाषायाः आगतं. सत्यव्रतशास्त्री इति तेन लिखित थाईलैंड रामायणस्य महाकाव्यस्य ज्ञानपीठ अपि आगतं. बहवः इदानीमपि लिखन्तः महाकवयः अस्मिन् भारतवर्षे वर्तन्ते. सहस्राधिकानि महाकाव्यानि पठितुम् अस्माकं शक्तिः नास्ति. अतः 5 महाकाव्यानि अवश्यं पठनीयानि इति पंडिताः अभिप्रयन्ति. कानि तानि 5 महाकाव्यानि इति चेत् महाकवेः कालिदासस्यैव सरस्वतेः अवतारभूतस्य महाकाव्यद्वयं रघुवंशः कुमारसम्भवः. तथैव माघस्य शिशुपालवधः, भारवेः किरातार्जुनीयम्. अनन्तरं श्रीहर्षस्य नैषधीयचरितं नैषधम् इति 5 महाकाव्यानि. यद्यपि सर्वाणि महाकाव्यानि पठितुं न शक्यते, तथापि अवश्यं 5 महाकाव्यानि पठनीयानि सन्ति इति 5 महाकाव्यानि उच्यन्ते. रघुवंशः, कुमारसम्भवं, शिशुपालवधः, किरातार्जुनीयं, नैषधञ्च 5 महाकाव्यानि. एतेषां 5 महाकाव्यानां व्याख्या मल्लिनाथसूरिणा अत्रस्तेन तेलंगाणा राज्यनिवासिना कोलाचलं कुल्चारमिति वर्तते तस्य नाम. इदानीं कोलाचलमेव कथनरूपेण कुल्चारमिति ग्रामः नर्सापुर समीपे रामायणपेटतः नर्सापुर मण्डलं वर्तते. तत्र कुल्चारमिति ग्रामः वर्तते. तत्र मल्लिनाथसूरिणः आसन्. तैः
व्याख्यानचक्रवर्ती इति। तेन व्याख्यानं लिखितम्, अत एव एतानि काव्यानि प्रसिद्धिं गतानि। यदा शङ्कराचार्येण भाष्यं लिख्यते चेत् केवलं 10 उपनिषदः एव प्रसिद्धाः। विष्णुसहस्रनामपि प्रसिद्धिं प्राप्तं, भगवद्गीतापि प्रसिद्धिं प्राप्तं, सनत् सुजातीयमपि। किमर्थमित्येत् ब्रह्मसूत्राण्यपि शङ्कराचार्येण भाष्यं लिखितं, प्रसिद्धिः भवति। तथैव एतेषां पञ्चमहाकाव्यानां प्रसिद्धिः किमर्थमागता चेत् व्याख्यानचक्रवर्तिना मल्लिनाथसूरिणा व्याख्या लिखितानि। अत एव तेषाम् आसेतु हिमाचलं प्रसिद्धिः वर्तते। तेषु महाकाव्यद्वयं सरस्वती अवतारमूर्तिना सन्देहः नास्ति। महाकविः, अस्माकं जातीयकविः, भारतदेशजातीयकविः। किमर्थमित्येत् भारतीयतां ज्ञातुं तस्य कृतयः एव आधारं भवन्ति। इदानीं भारतीयाः नाम्ना भारतीयाः, मेकालेन उक्तं भारतीयाः केवलं रक्तेन भारतीयाः भवन्तु, तादृशं विद्याविधानम् अस्तु इति बहुप्रयासं कृत्वा तादृशं विद्याविधानं तेन स्थापितं, येन इदानीन्तन भारतीयाः नाम्ना भारतीयाः, वेषां वा भूषा वा एतद् भारतीयता भवति वा? भारतीयता नाम किं, कथं भारतीयैस्तातव्यम् इति ज्ञातुं केवलं कालिदासकृतयः एव तत्र प्रकाशं ददन्ति। कथं भारतीयेन भवितव्यं? रघुवंशं पठतां ज्ञायते। आज सोहमाजन्मशुद्धानाम् आफलोदय कर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम्। रघुवंशराजानः कीदृशाः, तादृशाः ते। बाल्यं केवलम् अध्ययनाय, यौवनमात्रं केवलं सुख अनुभवाय, वार्धके मुनिवृत्तीनां योगेन अन्ते तनुच्चजाम्। शैशवे अभ्यस्तविद्यानां, यौवने विषयैषिणां, वार्धके मुनिवृत्तीनां योगेन अन्ते तनुच्चजाम्। केते भारतीयाः? शैशवे अभ्यस्तविद्या, टोटल चाइल्डहुड डेडिकेटेड टू अक्वायर नॉलेज। सरस्वत्याः अनुग्रहं प्राप्तुं शैशवं सर्वं समर्प्यते ते भारतीयाः। केवलं यौवनं यावत् वर्तते तावत् एव विषयोपभोगं कुर्वन्ति, तावत् कालमेव। तदनन्तरं वार्धके मुनिवृत्तीनां, वार्धक्ये गृहे एव न सन्ति ते, तृतीयाश्रमं स्वीकृत्य, तृतीयाश्रमं नाम वानप्रस्थं स्वीकृत्य वनं गच्छन्ति। तत्र मुनिजीवितं यापयन्ति। यमस्य आह्वानात् पूर्वमेव योगेन अन्ते तनुच्चजाम्। ते एव शरीरं ददन्ति। हे यमधर्मराज, आगम्यतां, मम शरीरं नीयतामिति समर्पणभावेन ते भारतीयाः। वानप्रस्थे स्थित्वा मृच्छवे आह्वानं कथयन्, हे मृत्यो आगच्छ, मम लक्ष्यं मया कृतं,
शरीरं नीयतामिति ये ददन्ति ये समर्पयन्ति मृच्छवे ते भारतीयाः। कालिदासः कथयति शैशवे अभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेन अन्ते तनुत्यजाम्। गृहस्थजीवनमपि केवलं सन्तानाय एव सन्तानार्थमेव गृहस्थजीवनं स्वीकुर्वन्ति ते भारतीयाः इति। भारतीयतां ज्ञातुं केवलं कालिदासकृतयः एव शरणं भवन्ति, अन्यत्र एतत् सर्वं न लभ्यते। रघुवंशं पठ्यते चेत् सन्तानं नास्ति, गोसेवा क्रियताम्, एतत् भारतीयता भवति। सन्तानप्राप्तिः, लक्ष्म्याः अनुग्रहः वर्तते, धनं वर्तते, किं करणीयं? रघुमहाराजः सर्वजित्यागं कृतवान्। यत् धनं वर्तते, यत् राज्यं वर्तते, सर्वमपि दानं कृतवान्। धनप्राप्तिः दानं भोगो नाशः, भर्तृहरिणा उच्यते। धनप्राप्तिः केवलम् अनुभवाय न, प्रथमं दानं, दानं भोगः नाशः, तिस्रो गतयो भवन्ति धनस्य। तादृशः रघुमहाराजः सर्वस्वं त्यक्तवान्। यदा मुनिः आगतः अर्घ्यपाद्यं दातुं मृण्मयपात्राणि सन्ति, सर्वं दत्तं, सर्वं दानं कृतं, विश्वजित्यागः। सः भारतीयः भवति। श्रीरामस्य विषये किं कर्तव्यं, किं वक्तव्यम्? आदर्शमानवः कथं भारतीयैः स्थातव्यं नाम श्रीराम इव स्थातव्यम्। एकपत्नीव्रतः, एकबाणधरः, एकवचनधरः, प्राण जाय पर वचन न जाय, ते भारतीयाः भवन्ति। न केवलं श्रीरामः, तस्य पुत्रोऽपि कुशः अपि रघुवंशे कथयति कीदृशः कुशः। रात्रौ राजानः वेषम् अन्यं वेषं धृत्वा प्रजानां योगक्षेमं ज्ञातुं तत्र तत्र गच्छन्तः आसन्। तथैव कुशः अपि रात्रौ देशानां योगक्षेम ज्ञानाय कुशराजा अपि रात्रौ गच्छन् आसीत्। यत्र यत्र कुशः गच्छति तत्र तत्र एका स्त्री तम् अनुसरति वर्तते। सर्वं भ्रमणं कृत्वा पुनः स्व अंतःपुरम् आगतवान् कुशः। सा स्त्री अपि आगता। तदा सः उक्तवान्, हे मातः, त्वं न जानासि वा? सूर्यवंशीयाः वयं, रघुवंशीयाः वयं, श्रीरामस्य पुत्रोऽहम्, एकपत्नीव्रतं वर्तते मम पितुः, तस्य पुत्रः अहम्। परस्त्रियः मातृवत् परदारेषु इति मातर इव वयं पश्यामः। किमर्थं मम शय्यागारं प्रति आगमिष्यसि? सा भारतीया भवति। तदा सा कथितवती, हे महाराज, त्वं यदा चिन्तयसि तादृशः अहं न। अहम् अयोध्या नगर अधिदेवता। एकाकी राजा चरति इति तस्य रक्षणं कर्तव्यमिति एतां रूपं स्वीकृत्य अहम् आगतवती इति कथयति। नाम कीदृशी चरित्रं तस्य। एवं भारतीयतां ज्ञातुं पंचमहाकाव्यानि, विशेषतया कालिदासवाक्यानि। तत्र रघुवंशं, कुमारसम्भवं,
रघुवंशे 19 अथवा 90 सर्गाः सन्ति 19 रघूणां वंशः रघुवंशः केवलं रघुमहाराजस्य चरितं न रघुवंशीयानां राज्ञां चरितं विशिष्य पंच राज्ञां तु विपुलतया वर्णितं प्रथमं दिलीपः दिलीपस्य पुत्रः रघुमहाराजः रघुमहाराजस्य पुत्रः अजः अजः अजमहाराजः अजमहाराजस्य पुत्रः दशरथः दशरथस्य पुत्रः श्रीरामः श्रीरामस्य पुत्रः कुशः एतेषां षण्णां चरितं तु विपुलतया वर्णितं तदनन्तर राज्ञामपि तत्र कुशस्य पुत्रः अतिथिः एवं रीत्या तेषामपि चरितं वर्णितं किन्तु संक्षेपतया अन्ते एकः अग्निवर्णः गर्भान्धः जन्मना एव नेत्रविहीनः केवलं तृतीय पुरुषार्थमेव तस्य परमं लक्ष्यं धर्मः नास्ति अर्थः नास्ति मोक्षः नास्ति केवलं तृतीय पुरुषार्थः रावणासुर इव रावणस्यापि एकैकं लक्ष्यं तृतीय पुरुषार्थः अग्निवर्णः गर्भान्धः अग्निवर्णः सर्वदा अंतःपुरे एव वसति किं भवति तस्य जीवितं जीविते यत् लक्ष्यं नास्ति कर्तव्यं नास्ति धर्मः नास्ति धर्मं नाचरति प्रजापरिपालनमपि न करोति केवलम् अंतःपुरे वसति तस्य पर्यवसानं किं भवति कालिदासः कथयति कर्मभूमिः एषा यत् क्रियते तस्य कान्सिक्वेन्सेस् फलितम् अनुभवितव्यं यज्जत् कर्म शुभाशुभं शुभं करोषि चेत् शुभफलितम् अशुभं करोषि चेत् अशुभफलितम् अत्रैव फलितं स्वर्गनो नरकौ वर्णनं वर्तते किन्तु अस्मत्कृतस्य पुण्यस्य वा पापस्य वा अनुभवः अस्मिन्नेव जन्मनि अच्युत्कटैः पुण्यपापैः इहैव फलमश्नुते इहैव अस्मिन् जन्मनि एव अस्मिन् लोके एव तस्य कृते पुण्यं क्रियते चेत् स्वर्गगमनं पापं क्रियते चेत् नरकगमनम् इत्यादि वर्णनाः सन्ति भवेत् किन्तु अच्युत्कटैः पुण्यपापैः इहैव फलमश्नुते कीदृशः रघुवंशः साक्षात् सूर्यभगवतः उत्पन्नः वंशः सः सूर्यवंशः प्रत्यक्ष देवः सूर्यनारायण तस्मात् समुद्भूतः वंशः दिलीपः रघुमहाराजः अजमहाराजः दशरथमहाराजः श्रीरामचन्द्रः कुशः अतिथिः अन्ते अग्निवर्णः सर्वदा अंतःपुरे एव वसति प्रजानां न शृणोति प्रजापालनमेव न करोति 24 होराः राणीभिः सह वसति तस्य जीवितं किं भवति भवत्येव यदि पुण्यं क्रियते चेत् अन्ते शान्तिः उपलभ्यते शान्ति जीवनं भवति यदि पापः एव क्रियते चेत् अशान्तिमयं जीवितं रोगमयं जीवितं रोगः किमर्थम् आगमिष्यति अस्माभिः कृतमेव पापं रोगरूपेण पीड्यते यदि पापः क्रियते रोगरूपेण अस्मानेव अतः गर्भान्धः स्वकृतपापैः
राजयक्ष्मा टीबी पीडिता संजाता इति नाम कालिदासः ज्ञापयितुं प्रयत्नं करोति जीवितं क्षणभङ्गुरं वर्तते पवित्रतया नियमतया जीवनं यापयितव्यं नो चेत् तस्य फलं भवता एव अन्येन न भवता कृतं भवतैव अनुभवनीयम् इति बोधयितुं गर्भान्धेन अग्निवर्णनेन रघुवंशस्य परिसमाप्तिं करोति। दुःखं जायते कीदृशः दिलीपः तस्य सुदक्षिणा कीदृशी तेषां जीवितं कीदृशम् अतिपवित्रं जीवितं। महाराजा वसिष्ठसकाशं गत्वा कुलगुरुः वसिष्ठः अथर्वनिधिः अथर्ववेदनिधिः सः यदा सायंकाले तपः कुर्वन् सन्ध्यावन्दनं कुर्वन् आसीत् तस्य विघ्नः भवति इति कृत्वा आश्रमात् बहिरेव नीचैः स्थित्वा तस्य कृते प्रतीक्षां करोति। यदा सन्ध्यावन्दनादिकं कृत्वा ऋषिः आगमिष्यति तस्य पादाभ्यां पतति। महाराजः कीदृशः ऋषिः कीदृशः। तदा किमर्थं भवताम् आगमनमिति प्रश्ने सर्वं भवान् जानाति मया किं वक्तव्यमिति विनयः। भवान् जानाति सर्वं किं मया वक्तव्यं तव ज्ञायते सर्वम् इति विनयेन बोधयति। तदा सः कथयति दिलीपः एकवारं भवता देवदानवयुद्धः सञ्जातः इति कृत्वा देवानां साहाय्यं कर्तुम् इन्द्रस्य पक्षतः युद्धं कर्तुं स्वर्गं गतवान्। आगमनसमये तत्र मन्दाकिनी गंगा नामका जलप्रवाहः न गंगा नाम त्रिमूर्तिमयी गंगा। अस्माभिः ब्रह्माणं विष्णुं परमेश्वरं द्रष्टुं वयं शक्ताः किं किमर्थमित्येतत् तादृशप्रयत्नः न कृतः। तेन अवश्यं दर्शनं दीयते। पञ्चवर्षीयः ध्रुवः दर्शनं प्राप्तवान्। पञ्चवर्षीयः किन्तु तादृशप्रयत्नम् अस्माभिः न क्रियते। तत्र सत्यम् अङ्गीकर्तव्यं। कृतं वा अस्माभिः प्रयत्नं क्रियते चेत् अवश्यं सः दर्शनं ददाति। न ददाति वा? अदे प्रह्लादस्य वचनं श्रुत्वा स्तम्भे नरहरिरूपं धृत्वा आगतवान्। मीरा उच्यते चेत् तस्य विषं स्वयं पीत्वा तां रक्षितवान्। शबरी आहूयते च आगत्य तया दत्तानि फलानि स्वीकृतवान्। सः नागमिष्यति वा अस्माभिः आह्वानं क्रियते चेत्? किन्तु अस्माभिः प्रयत्नः एव न क्रियते। अस्माकं प्रयत्नलोपः वर्तते। सः करुणामयः दयामयः दर्शनं दातुमिच्छा तस्य वर्तते किन्तु वयं दर्शनं नेतुं प्रयत्नः न क्रियते। प्रयत्नलोपः एव तत् प्रयत्नलोपः एव। तादृशमहानुभावाः दिलीपः अरुन्धती वसिष्ठः सुदक्षिणा इति दिलीपस्य पत्नी कीदृशी सा पतिव्रता। वसिष्ठः उक्तवान् स्वर्गात् आगमनसमये तत्रैव गंगा मंदाकिनी मंदाकिनी नाम जलं न जलप्रवाहः न। अस्माभिः ब्रह्मा विष्णु महेश्वरः
न पश्यामः, वयं दर्शनं न कुर्मः। किन्तु गंगा नाम ब्रह्मणः तत्र वर्तते, ब्रह्मस्पर्शः वर्तते गंगायाः। ब्रह्म कडिगिन पादं तथा ब्रह्मस्पर्शः गंगायां वर्तते। विष्णोः पादस्पर्शः तत्र वर्तते। शिवस्य शिरोस्पर्शः तत्र वर्तते। गंगा नाम त्रिमूर्तिमयी गंगा। ब्रह्मा विष्णु महेश्वरान् वयं न पश्यामः, किन्तु गंगां द्रष्टुं शक्यते, स्प्रष्टुं शक्यते, स्नानं कर्तुं शक्यते, पाप अपनोदनं कर्तुं शक्यते गंगया। तादृशी गंगा, गंगा नाम साधारणा स्त्री न, सर्वेषां पापान् निवारयति, सा गंगा भवति। तादृशी गंगा। हे दिलीप, त्वं स्वर्गात् भूमिम् आगच्छन् तत्र गंगा वर्तते। गंगायाः समीपे एव कल्पवृक्षः वर्तते। कल्पवृक्षछायायां कामधेनुः वर्तते। किं त्वया कर्तव्यं? गंगायां स्नानं कर्तव्यं वा न वा? कामधेनुः वर्तते, तस्य पादस्पर्शः कर्तव्यो वा न वा? कल्पवृक्ष, तत् साष्टाङ्गप्रणामः कृतं वा? केवलं सुदक्षिणामेव अंतः चिन्तयन् तस्याः सौन्दर्यं स्मर्यमाणः कामधेनुं न नमस्कृतवान्। मर्यादा न कृता, कामधेनवे कृता। तदा कामधेनुः शापम् अदात्, हे राजा, त्वं माम् अवमानं कृतं मह्यम्, अतः तव मम सन्तति आराधना करणेनैव सन्तानः भवति, नो चेत् सन्तान एव न भवति इति शापं दत्त। कामधेनुः शापं दत्तवती। गंगा प्रवाहेन तत् न श्रुतं भवता। मया तु अत्रैव स्थित्वा सर्वं ज्ञातुं शक्यते। ऋषिः कथयति, तत् शापस्य फलितमेव। अतः तस्याः कामधेन्वाः पुत्री नंदिनी आश्रमे वर्तते। अतः श्वः प्रभृति किं करणीयं? नंदिन्याः सेवा करणीया। प्रातःकाले तां नीत्वा अटवीं तत्र भ्रमणं परिक्रमं सुदक्षिणा करोति। सा प्रदक्षिणं करोति, प्रदक्षिणत्रयं करोति। हरिद्राचूर्णं, कुङ्कुमाविलेपनम्, अक्षतान्, पुष्पमाला सर्वं ददाति। तदनन्तरं केवलम् आश्रमस्य अवधिपर्यन्तमेव स्त्रीभिः गन्तव्यम् इति कृत्वा सा पुनः रिटर्न् आगमिष्यति। त्वया तु नन्दिनीं नीत्वा वनौ यत्र यत्र सा गन्तुमिच्छति तत्र यत्र तां नेतव्यमेव। यदा यदा सा भक्षणं करोति तस्मिन् काले एव त्वया भक्षणं कर्तव्यं। यदा सा पानं जलं पिबति तस्मिन्नेव त्वयापि जलं पातव्यं। यदा नन्दिनी विश्रान्तिं गच्छति तस्मिन् काले एव त्वयापि विश्रान्तिः करणीया। अनुसरणं कर्तव्यं। फॉलो दट् वन्, अनुसरणं। यदि शय्यां करोति त्वमपि शय्यां करणीयं। सः भोः खादति त्वमपि खादनीयं। यदि सः जलं पिबति तादृशरूपेण त्वया सेवा करणीया इति दिलीपः कथयति। अङ्गीकृतवान् दिलीपः अङ्गीकृतवान्, अवश्यं करोमि इति नन्दिनीं नीत्वा प्रत्यहमपि वनं नीत्वा तस्यै आहारभक्षणाय अवकाशकल्पनम्। एकस्मिन् दिने सिंहः आगतः। नन्दिन्याः उपरि सिंहः गत्वा तं भक्षितुं प्रयत्नं कृतवती। तदा दिलीपः आगत्य, हे सिंह, नन्दिनीं मा भक्षयतु। यदि आहारः अपेक्षते चेत् मां भक्षयतु, मां नयतु, किन्तु नन्दिनीं त्यज इति नन्दिनी प्राणरक्षणं करोति। नन्दिन्यैव परीक्षा कृता, तत् कल्पनं कृतं।
तस्यां परीक्षायाम् उत्तीर्णः दिलीपः तदा वरं ददाति अनुरूपः पुत्रः अनुकूलः पुत्रः गुणसद्गुणवान् पुत्रः उत्तमः पुत्रः भवति इति। तदनन्तरं तयोः दम्पत्योः पुत्रः कः? रघुमहाराजः। तावत्पर्यन्तं सूर्यवंशः यदि रघुमहाराजस्य जन्म सञ्जातं तस्य वंशस्यैव नामैव परिवर्तनं कृतं रघुवंशः। रघुमहाराजः कीदृशः महानुभावः विश्वजिद्यागं कृत्वा सर्वां सम्पदं तस्य सकाशे एकमपि नाणकं नास्ति सर्वं सम्पदं सर्वेभ्यः दत्तवान्। तादृशः दानशीलः तस्य समीपे शिबिः रन्तिदेवः न ततोपि अधिकः रघुमहाराजः। धर्मपालनं तदा एकः शिष्यः वरतन्तोः शिष्यः कौत्सः अगस्य गुरुदक्षिणा मम गुरवे दातव्या भवति। अयं कौत्सः वरतन्तु गुरु समीपे अध्ययनं करोति। अध्ययनं कृतं तदनन्तरं कौत्सः उक्तवान् अहं गृहं गच्छामि अनुमतिः दीयताम्। तदा गुरुणा उक्तम् अनुमतिः दीयते न किमपि गुरुदक्षिणां स्वीक्रियताम्। अरे मम गुरुदक्षिणा अपेक्षते चेत् अत्र अरण्ये वसामि वा आश्रमं संस्थापयामि वा नगरे स्थित्वा अधिकं धनार्जनं न तथा कर्तुम् अहं सर्वं त्यक्त्वा वानप्रस्थाश्रमी भूत्वा अरण्ये वसामि केवलं वेद अध्यापनम् अध्यात्मग्रन्थ अध्यापनं करोमि मम कृते गुरुदक्षिणा अपेक्षते वा मास्तु गुरुदक्षिणा। तदा सः उक्तवान् न न न अम्मो गुरुदक्षिणा मदत्वा ज्ञानं नीयते चेत् पापं भवति अतः गुरुदक्षिणा अवश्यं नीतव्या नो चेत् मम अध्ययनं निरर्थकं भवति इति गुरुं प्रति बहु तदा गुरुः चिन्तितवान् एषः नागच्छति अतः किमपि कथयित्वा एनं प्रेषयामि इति। अरे कौत्सः मया किं पाठितं भवते कृतः इति उक्तवान्। तदा कौत्सः उक्तवान् 14 विद्याः भवता पाठितं 14 types of knowledge you have given to me। तदा चेत् मह्यमपि 14 कोटिः दीयताम् इत्युक्तवान्। नाम तस्य धन अपेक्षा नास्ति एषः गच्छतु नो चेत् एवमेव कथयति धनं दीयतां 14 कोटिः। तदा सः शिष्यः उक्तवान् ओन्ली 14 अत्यल्पम् अति अल्पं 14 नाम एवं गत्वा नीत्वा गच्छामि अति अल्पं भवता निवेदितम् गुरु अत्रैव स्थीयताम् अत्रैव सन्नद्धो भूत्वा स्थीयतां 14 लक्षाः दीयन्ते गणनां क्रियताम्। अरे कीदृश अस्य सकाशे 14 रूप्यकाणि अपि नास्ति किन्तु 14 कोटिरूप्यकाण्यपि अस्मिन् क्षणे एव दास्यामि गणनां कर्तुं सिद्धो भव इति कथयति। मूर्खः वा अयमिति गुरुः हसति स्म। अस्य धैर्यं किमिति चेत् अस्माकं राजा वर्तते रघुमहाराजः। तस्य सकाशे गत्वा हे रघुमहाराज 14 कोटिः दीयतां मया गुरवे गुरुदक्षिणा दातव्या इति चेत् सः नियतामिति ददाति तं नीत्वा अत्र आगच्छ गुरु गणनां क्रियताम् इति तस्य विश्वासः वर्तते। रघुमहाराजोपरि तादृशः विश्वासः वर्तते। अत एव उक्तवान् अन्यस्मिन् क्षणे एव आगमिष्यामि इति। यदा अयं तत्र गतवान् अयोध्यां सः रघुमहाराजः अर्घ्यपादादिकं नीत्वा अतिथये स्वागतं वक्तुम् आगतवान्। तस्य हस्ते मृण्मयपात्राणि सन्ति गुरुगुलु कुण्डलु। कौत्सः तद्दृष्ट्वा
एषः कथं 14 कोटि धनं दास्यति, कथं मया वक्तव्यम्? चन्द्रः यदि कृष्णपक्षे भवति चेत् न कोऽपि वाञ्छति तं, न कोऽपि याचते तं। मेघः अपि यदि जलविहीनः वर्तते चेत् चातकः अपि मेघं जलं न वाञ्छति, न याचति। जलं तत्र भवति वा न वा इति दृष्ट्वैव चातकः मेघं जलाय वाञ्छति। एतादृशं दातारं महादाता, किन्तु इदानीन्तनकाले मृण्मयपात्रैः, एकस्मिन् मृण्मयपात्रे जलम्, अन्यस्मिन् मृण्मयपात्रे कुङ्कुम, हरिद्राचूर्णं, अक्षता, दर्भ सर्वं नीत्वा अतिथिसत्कारं कर्तुं मृण्मयपात्राणि नीत्वा आगतवान्। कथं तस्मै निवेदयामि 14 कोटि धनं दीयताम् इति? तस्य समीपे भवति वा? जलरहितं मेघं याचकोऽपि न चातकोऽपि न याचते इति रघुमहाराजः कथयति। अस्माभिः पृष्टव्यं नाम दाता कीदृशः इति दृष्ट्वा तत्र याचना कर्तव्या वा? तस्य सकाशे पीडा एव भवति किल, बाधा भवति किल, तस्य कृते बाधा दातुं शक्यते वा इति अयं मौनेन स्थितवान्। तदा रघुमहाराजः उक्तवान्, एक उत्सव मम अग्निहोत्रशालायां नित्याग्निहोत्री अयं रघुमहाराजा नाम नित्याग्निहोत्री। सायं प्रातः अग्नेः हवनं करोति नित्याग्निहोत्री। मम अग्निहोत्रशालायां 3 अग्नयः सन्ति। आहवनीयः गार्हपत्यः दक्षिणाग्निः। त्वमपि तत्र गत्वा 4थः अग्निरिव। तस्य उदारस्वभावः। तत्र भवद्भिः स्थीयतां, भवतः मनसि यद् वर्तते अवश्यं श्वः प्रातःकाले तस्य परिपूर्णं करोमि। तेन नोक्तं, किन्तु अयं ज्ञातवान्। श्वः प्रातःकाले सूर्योदयकाले आगम्यतां कौत्सा, 14 कोटि गणनां क्रियताम्। अत्र 14 लक्षाः न, 14 सहस्राणि न, 14 शतानि न, अन्ततः 14 रूप्यकाण्यपि नास्ति रघुमहाराजस्य कासे। किन्तु सः उक्तवान्, श्वः प्रातःकाले सूर्योदय समये आगत्य 14 कोटि धनं नीयताम्। महानुभावः सः। अरे मम भवनम् अतिथिः आगतः नाम तस्य अभिलाषा पूरणीया एव। मम जन्म तदर्थमेव आगतं, महानुभावानाम् अभिलाषा पूरणायैव। अयं गुरवे दातुं, गुरुदक्षिणां दातुं 14 कोटिः दातव्यं किल? एतद् राज्ञः कर्तव्यं भवति। मम समीपे नास्ति। प्रायशः वयं सर्वेपि यः कोऽपि याचकः आगमिष्यति चेत् यदि सः धनं वाञ्छति, पीडां ददाति, न गच्छति, दीयतां दीयताम् इच्छेत्, अस्माकं सकाशे चिल्लर नास्ति इति एकम् असत्यम् उक्त्वा यद्यपि अस्माकं पुटके भविष्यति, असत्यम् अकस्मात् आगमिष्यति, मेकानिकल्ली, वितौट् एनी एफर्ट्स्, नो चेञ्ज्। एकम् असत्यं कथयित्वा तं प्रेषयामः। रघुमहाराजात् उक्तवान्, वास्तविकतया तस्य समीपे एकमपि नास्ति। किन्तु सः उक्तवान्, प्रातःकाले श्वः सूर्योदय समये हे कौत्स आगम्यतां, 14 कोटि धनं गणनां कृत्वा नीयताम्। अयं चिन्तितवान्, कथं दास्यति? ट्रेजरी मध्ये एकं पैसापि नास्ति, नाण्यम् एकमपि नास्ति। किन्तु वचनम् उक्तवान् नाम प्राण जाय पर वचन न जाए। रघुकुल रीति सदा चली आई। रघुकुल रीति है, रीति संप्रदायः एतद् वर्तते। एकवारं वचनं दत्तं नाम तत् सत्यमेव भवति इति सः अग्निहोत्रशालायां गत्वा 4th अग्निरिव तत्र
नाम सः उक्तवान् नाम श्वः अवश्यं ददाति, प्रातःकाले तद् नीत्वा अहं गच्छामि, गुरवे दास्यामि इति चिन्तामुक्तः निद्रितः अयं। किन्तु राजा शयनागारं तत्र गत्वा मया उक्तं 14 कोटिः इति कथं दातव्यं? न मम समीपे अयोध्यानगरे ये सन्ति तेषां सकाशे अपि तादृशं धनं नास्ति। यत् वर्तते सर्वं धनं मया दानं कृतं। दानं नीत्वा ब्राह्मणाः तेषां ग्रामानि न गतवन्तः, तेपि अत्र न सन्ति इति एतस्य निद्रा नागमिष्यति। किमर्थं चेत् वचनं दत्तं, श्वः दातव्यमेव। तदनन्तरं तस्य फ्लाश् आगतं। उक्तवान्, अम्मा समाधानः आगतः। वर्तते सः धनिकः वर्तते, तस्य सकाशे 14 न कोटि अनन्तं धनं वर्तते। कुबेरः वर्तते। वेङ्कटेश्वर स्वामी अपि यदा विवाहं कर्तुं पद्मावत्या साकं, तदपि विवाहः अत्यन्त वैभवोपेतेन, आकाशराजस्य पुत्री सा, राजपुत्र्या सह विवाहः नाम तादृशः वैभवोपेतः भवतु। किन्तु वेङ्कटेश्वर स्वामिनः सकाशे एकं नाणकमपि नास्ति। वकुलादेवी अतिशुद्धा, धनमेव नास्ति, किन्तु वैभवतया विवाहं करणीयं। किमर्थमित्येत् राजपुत्री सा। कः वर्तते? अन्यः कः? कुबेरः एव। चलो, रघुमहाराजा चिन्तितवान्, सः वर्तते। सेनाधिपतिम् आहूतवान्, हे सेनाधिपति, श्वः प्रातःकाले ब्राह्मी मुहूर्ते एव 4:00 एव अस्माभिः अत्रतः अलकापुरी कुबेरनगर्याः उपरि अटाक्, धनं दातव्यम्। एषा वार्ता अत्रतः कुबेरस्य समीपम् आगतं। कुबेरः श्रुतवान्, श्वः प्रातःकाले रघुमहाराजः आगमिष्यति, ततः पूर्वमेव किमपि करणीयम्। यदि सः आगमिष्यति, धनं नयति, राज्यं नयति, मम प्राणानपि नयति। अतः ततः पूर्वमेव करणीयमिति रात्रौ कनकवर्षं प्रारभ्य। कनकवर्षम् अयोध्यानगरे सर्वत्रापि कनकं बङ्गारुवाना। यदा 3 सञ्जातं सर्वेषाम् आङ्गणेषु कनकमुद्राः, तानि मुद्राण्यपि सर्वे कथितवन्तः, एते मुद्राः अस्माकं मास्तु, अस्माकं धनं न। किमर्थं धनं? तत् श्रुतम्। एकः शिष्यः आगतः गुरुदक्षिणां दातुं, तदर्थम् एषः कनकवर्षः आगतः इति तत् कनकमुद्राणि सर्वाण्यपि एकत्रीकृत्य राज्ञे निवेदितवन्तः। अयोध्यायां कासुलवर्षं कनकवर्षम् आगतं महोदय, 14 कोटिना तत् अधिकमेव वर्तते। तदा दिलीपः उक्तवान्, एतद् वर्षं किमर्थम् आगतं? कौत्सकृते गुरुदक्षिणा दातव्यमेव। अतः अधिकं यत्किमपि वा भवतु, तत्सर्वमपि तस्मै एव दातव्यम् इति कनकमुद्राणि सर्वाणि एकत्रीकृत्य कौत्सम् आहूय, हे कौत्स, कनकवर्षः भवतः आगमनानन्तरम् इतः न भूतो न भविष्यति। इतः पूर्वं कदापि कनकवर्षः न सञ्जातः, आगामी अपि न भवति। इट् इस् एक्स्क्लूसिव्लि फॉर यू। एतत् किमर्थम् आगतं? तव कृते आगतम्। अतः एतत् सर्वमपि त्वया एव नीतव्यम्। सः कथयति, केवलमहं 14 कोटिः, ततः एकम् अधिकमपि नाणकं न स्पृशामि। मम धनमपेक्षितं नास्ति, केवलं गुरवे गुरुदक्षिणा दातव्या इति अहमत्र आगतवान्। मया किं क्रियते धनेन? धनं किमर्थं मम?
धनेन महत् कष्टं भवति। मम मास्तु धनं, धनमस्ति चेत् तस्य रक्षणं कर्तव्यं, नो चेत् तस्य अधिकं कथं कर्तव्यमिति। अरे सर्वं लक्ष्यं त्यक्त्वा तस्मिन्नेव सर्वसमयः वृथा भवति, तस्य निद्रापि नागमिष्यति धनिकाय कृते। अतः ये रघुमहाराज मम केवलं 14 कोटिः दीयतां, तदपि गुरवे दत्त्वा अहं मम गृहम् अहं गच्छामि। We will lead a poor life at the same time. We want very poor life. Poverty and purity go together. We don't want this rich life. No, we don't want. अयं राजा कथयति, हे रे कौत्सा, एतद् वर्षं भवतः कृते आगतं, त्वया एव नीतव्यमिति एषः कथयति। सः कथयति, अहं 14 कोटिः अधिकम् एकं नाणकमपि न स्पृशामि इति। द्वयोः महान् युद्धः सञ्जातः, तत् वाग्युद्धः। सः कथयति तत् सर्वं नीतव्यमिति, राजा कथयति। सः कथयति 14 कोटिः अधिकम् एकं नाणकमपि न स्पृशामि। अयोध्यावासिनः सर्वे विस्मिताः सञ्जाताः। तदा आलस्यं सञ्जातमिति गुरुरपि तत्र आगतः। एतत् दृष्ट्वा कीदृशः महाराजः, कीदृशः गुरुः राजा कथयति, वर्षमागतं सर्वं धनं त्वया एव नीतव्यमिति। शिष्यः कथयति, केवलं मया 14 कोटिः अभ्यर्थिताः, ततः अधिकम् एकं नाणकमपि न स्पृशामि इति। एतादृशः। अतः मया एतत् 14 कोटिः नीतव्यं वा? उच्यताम्। हे महाराज, प्रजानां योगक्षेमाय एतत् सर्वं समर्प्यताम्। मम मास्तु, मत्शिष्याय मास्तु, यस्य कस्य प्रजा योगक्षेमाय। अत्रस्थ अयोध्यावासिनः सर्वे यदा सन्तुष्टाः भवन्ति, तादृशरीत्या भवता कर्तुं शक्यते महाराज। एतत् धनं वरतन्तु महर्षिः। तादृश भारतीयता नाम तादृशी भारतीया भवति। रघुमहाराजः नाम तस्य पुत्रः अजमहाराजः। यदा पुत्रः यवनं प्राप्तवान्, तदा स्वयंवरः, इन्दुमती स्वयंवरः। पुत्रं प्रति उक्तवान्, हे पुत्र गम्यताम्, अस्माकं सम्प्रदायः वर्तते, तत्र गत्वा स्वयंवरे विजयं प्राप्य पत्नीम् आनीतव्यं भवति, गम्यतां, स्वयंवरे गम्यतां। सः स्वयंवरे गच्छति, तत्र एकं श्लोकं, सर्वाणि श्लोकानि मनोहराणि सुन्दराणि, किन्तु एकं श्लोकं तु कालिदासस्य नाम एव। तावत्पर्यन्तं साधारण कालिदासः, यदा अनेन एतत् श्लोकं लिखितं, तदनन्तरं ते उक्तवन्तः, कालिदासः अद्य प्रभृति त्वं साधारण कालिदासः न, अद्य प्रभृति भवान् दीपशिखा कालिदासः, दीपशिखा कालिदासः। इन्दुमती स्वयंवरे सः कथयति, सर्वे राजानः, राजपुत्राः सर्वे समागताः। भारतदेशे ये सन्ति राजपुत्राः, ते सर्वेपि अत्र आगताः। इन्दुमती हस्ते पुष्पमालां धृत्वा एकैकस्य राजपुत्रस्य सकाशं गच्छति स्म। सा परिचारिका तेषां परिचयादिकं ददाति। अयम् अंगमहाराजः, अयं वंगमहाराजः, अयम् एकैकस्य परिचयम्। एतस्यां विद्यायाम् अयं प्रवीणः, महागुणयुक्तः इति एकैकस्य परिचयं ददाति। यस्य राजपुत्रस्य सम्मुखे सा आगता, तदा राजपुत्रः अत्यन्तसन्तुष्टः सन् इन्दुमती मामेव परिणयति, मम अर्धांगिनी भवति, सा मम गृहलक्ष्मीरूपेण आगमिष्यति इति
तस्याः आगमनानन्तरं तस्य मुखं विस्फारितं ट्यूबलाइट अधिकं कान्तियुक्तं सञ्जातं, किन्तु यदा सा तं त्यक्त्वा अन्यत्र अन्यराजपुत्रसकाशं गच्छति चेत् तस्य मुखम् इदानीम् एतावत्पर्यन्तं शुभ्रं कान्तियुक्तम् आसीत्, किन्तु यदा इन्दुमती किञ्चित् अन्यराजपुत्रसकाशं गतवती तस्य राजपुत्रस्य मुखं श्यामं सञ्जातम् इति दीपशिखा रूपेण इन्दुमतीं तत्र तोलनं कृत्वा, इदानीं साधारणकालिदासः न, दीपशिखा कालिदासः सञ्जातः। इन्दुमती नाम दीपशिखा। यदा दीपशिखां नीत्वा भवनस्य सकाशे गम्यते चेत् तद्भवनम् अतिसुन्दरम् अतिमनोहरं प्रकाशमानं दृश्यते। यदि दीपशिखां तत्रतः अन्यत्र नीयते चेत् एतद्भवनं श्यामवर्णं भवति, कृष्णवर्णं दृश्यते। तदैव एकैकस्य राजपुत्रस्य स्थितिः इति इन्दुमतीं दीपशिखया तोलनं कृत्वा, दीपशिखा कालिदासः, दीपशिखा कालिदासः सञ्जातः। तादृश पराक्रमशाली न सापि इन्दुमती अपि साक्षात् महालक्ष्मी महासरस्वती महाकाली तादृशी सा। तादृशीं सुतम् अजमहाराजं स्नुषाञ्च इन्दुमतीं प्राप्य रघुमहाराजः अचिन्तयत्, वार्धके मुनिवृत्तीनां मया अत्र न स्थातव्यं, कदा आयुः गच्छति न जाने वयं, तावत्पर्यन्तमेव चत्वारः आश्रमाः सेवनीयाः भवन्ति। तत्र ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमोऽपि अयोध्यायां स्थित्वा एव मया तदपि कृतम्। इदानीम् अवशिष्टं वर्तते सन्यासाश्रमः। यस्य स्वीकारेण नरो नारायणो भवेत्, दण्डग्रहणमात्रेण नरो नारायणो भवेत् इति कथयति। हस्ते कमण्डलं दण्डं नीत्वा काषायवस्त्रधारणं कृत्वा स्वनामापि त्यक्त्वा, नामपरिवर्तनं वेषपरिवर्तनं सर्व तत् अन्यत् जन्मैव। पूर्वाश्रमः अन्यः, उत्तराश्रमः अन्यः। तादृश सन्यासाश्रमः मया स्वीकर्तव्यः। पुत्रवधूं च आहूय, अज अहं सन्यासं स्वीकर्तुम् इच्छामि, अनुज्ञां दीयताम्। किमर्थमित्येत् त्वं समर्थः सञ्जातः राज्यपरिपालनाय, पत्नी अपि आगता, अतः भवद्भिः अनुभवितव्यं। मया तु सर्वम् अनुभूतम्। अहं तु जीर्णपर्ण इव कदा पतामि न जाने, तावत्पर्यन्तमेव सन्यासाश्रमः स्वीकरणीयः। वेदान्तविज्ञानसुनिश्चितार्थः सन्यासयोगात् यतयो भवन्ति ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे। दग्रं हि पापं गगनं विशोकः यस्मिन् तदन्तस्तदुपासितव्यं यो वेदादौ स्वरः प्रोक्ता वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः महेश्वरः। महेश्वरो भवितुम् अहम् इच्छामि रे, अनुज्ञां दीयताम्। तदा अजः उक्तवान्, हे पितः, अम्मा ममोपरि वज्रपातः एतद्वचनं, त्वां विना अहं निवसामि वा वसामि वा? त्वां विना एतत् असम्भवम्।
यदि त्वं गच्छसि चेत् अहमपि आगच्छामि त्वया साकं, त्वं कुत्र भवति तत्रैव अहमपि भवामि, न मया सन्यास किमपि नोच्यतां, त्वया साकम् अहमपि। तस्य हठं दृष्ट्वा पिता रघुमहाराजः मानसिकसन्न्यस्तः, सः उक्तं मनसि सन्न्यस्तं मया सर्वं नाम मानसिकतया परिपक्वः, किन्तु पुत्रः पुत्रवधूश्च हठं कुर्वन्तः सन्ति, अनुज्ञां न ददन्ति। तदा उक्तवान्, तदा चेत् अहं किञ्चित् कर्म करोमि, अयोध्यायामेव, किन्तु राजभवनेन, राजभवनस्य किञ्चित् समीपे एव, अधिकं दूरं न, तत्र एकां पर्णशालां निर्मीय सन्यासाश्रमं स्वीकृत्य 100% सन्यासधर्मान् आचारं पालयन् तत्र वसति। किमर्थं चेत् भवतः हठं क्रियते, नो चेत् अहं गङ्गातीरं वनं गन्तुम् इच्छामि, किन्तु भवतः हठं दृष्ट्वा यस्य कस्यापि मनसः बाधा मा भवतु इति कृत्वा राजभवनसमीपे एव, तव समीपे एव, किन्तु पर्णशालायाम् उटजे अहं सन्यासी भूत्वा तदा अनुग्रहः। यदि भवान् अत्र स्थीयते चेत् मम चिन्तैव नास्ति। एकत्र राजभवनं, कीदृशं राजभवनं, ओह स्वर्गलोकादपि अधिक तत्र कल्पितं वर्तते, सुवर्णमयं सर्वत्र। तत् पार्श्वतः एव उटजं पर्णशाला, अत्र षड्रसोपेत भोजनं, तत्र कन्दमूलफल, तदेव कन्दं मूलं फलं। यदि तद् न लभ्यते चेत् जलं, यदि तदपि न लभ्यते चेत् वायुभक्षणं, प्राणायामः। तादृशनियमेन सह राजभोगेन एषः अजमहाराजः इन्दुमती राजभवने, राजभवनात् बहिः पर्णशालायां, तस्य नामापि इदानीं रघुमहाराजः नास्ति, सन्यासः स्वीकृतः, चतुर्थ आश्रमः स्वीकृतः सः, न केवलं वानप्रस्थं, वानप्रस्थात् अधिकमपि। तत्र कालिदासः कथयति, कथं पिता पुत्रौ द्वावपि अयोध्यायामेव सन्ति, एकः महाराजभवने, अन्यः पर्णशालायाम्, एकः षड्रसोपेतभोजनम्, अन्यः कन्दमूलफलादिकम्, एकः हंसतूलिकातल्पे शयनम्, अन्यः दर्भोपरि शयनम्, एकस्य महाराजवस्त्रम् अम्बरादिकं, सः काषायवस्त्रधारणम्, एतदपि दण्डधारणं करोति, प्रजानां पालनाय शिक्षां ददाति। सः दण्डं धृत्वा दण्डग्रहणमात्रेण नरो नारायणो भवेत्। एकस्मिन् हस्ते दण्डम्, एकस्मिन् हस्ते कमण्डलु, काषायवस्त्रं, सर्वदा ध्यानं, तदेव तस्य लक्ष्यम्। द्वावपि एकस्मिन्नेव प्रदेशे, किन्तु विपरीतस्वभावः, तादृशरूपेण ते वर्तन्ते इति तत्र एकस्मिन्नेव श्लोके पुत्रः कथं वर्तते, पिता कथं वर्तते, एवं रीत्या समीचीनतया तेन तत्र 8 श्लोकाः सन्ति, अवश्यं पठनीयानि। तत्रापि अर्थद्वयेन सः अपि दण्डं ददाति, सः प्रजाभ्यः अयं दण्डं धारणं करोति इत्येवं रीत्या द्वयोः तत्र जीवनं गच्छति। चेंज इज द नेचर ऑफ नेचर, नेचुरल चेंज, परिणाम, परिणति, परिवर्तनं
పరివర్తనం ప్రకృతి స్వభావ. శరీరం నీతం నామ శరీరం త్యక్తవ్యమేవ. येन केनापि वा भवतु, रामेणापि भवतु, कृष्णेनापि वा भवतु, शरीरं नीतं. शरीरं रघुमहाराजः शरीरं त्यक्तवान्. तदनन्तरम् अजमहाराजः परिपालनं करोति. तौ द्वौ कथं वर्तेते नाम निशाचन्द्राविव, रात्रि चन्द्रौ. इंदुमती रात्रि चेत अजः चंद्रः. रात्रिं विना चंद्रः न शोभते, चंद्रं विना रात्रिः न शोभते. तादृश अनुरागेण प्रेम्णा तत्र द्वाविति भेदः अपि नास्ति. अभेदः, अद्वैतम्. ऐक्यमच्च ऐक्यरूपेण एकरूपेण इव. विवाहात् पूर्वं द्वौ, विवाहानन्तरं राग एव अभवत् तत्र हरिद्रासुधयोरिव. अस्माकं विवाहे पाराणि पद्भ्यां ध्रियते. किमर्थमिति चेत् हरिद्रासुधा, सुधा अन्टे सुन्नं, द्वयोः संयोगानन्तरं हरिद्रा न भवति, सुधा न भवति, केवलं पाराणि एव भवति. तदा विवाहानन्तरं पतिः नास्ति, पत्नी नास्ति, दंपति. जाया च पतिश्च दंपति, दंपति. रागः एव भवति. तादृश जीवनम्, अनुरागमय जीवनं, प्रेममय जीवनं सर्वत्र विहरन्तः सन्ति. रात्रिचन्द्राविवतौ वर्तेते. आकाशात् एका पुष्पमाला आगत्य इंदुमत्याः शरीरे पतिता. तत् पुष्पमाला पातेन सा शरीर प्राणं त्यक्तवती. एतावत्पर्यन्तं सैव मम जीवितं, सैव मम सर्वमिति चिन्तितं तेन, किन्तु सा गता, इदानीं नास्ति. किं करणीयं? शोकं करोति, रोदति. कुत्र गता मम पत्नी? तां विना जीवनं यापयितुं तावत्पर्यन्तमेव भगवता पुत्रसन्तानः दत्तः. तस्य पुत्रः दशरथः. पुत्रोपि युवकः सञ्जातः. वारं वारं सैव स्मृतिपथम् आगमिष्यति. यत्र कुत्रापि पश्यति केवलम् इंदुमती, इंदुमती एव. तां स्मरन् स्मरन् अजमहाराजोपि शरीरं त्यक्तवान्. तया विना मम जीवितं मास्तु. यत्र सा गता तत्रैव अहमपि गच्छामि. तया साकमेव तत्रैव आनन्दम् अनुभवामि. विना तया मम जीवितं शून्यम्, अत्र न स्थास्यामि इति इंदुमतीं स्मृत्वा स्मृत्वा अजमहाराजोपि. तदनन्तरं दशरथः एका द्वे एकपत्नी नाम राजानो बहुवल्लभः. तेषाम् अनुमतिः वर्तते. कौसल्या, सुमित्रा, कैकेयी. पत्न्यः त्रयः सन्ति, किन्तु सन्तानं नास्ति. पुनः गुरोः सकाशं गत्वा, हे गुरो, सन्तानं नास्ति. ऋष्यशृङ्गम् आहूयत. तव जामाता ऋष्यशृङ्गः, तव दुहिता शान्ता, शान्ता भर्ता ऋष्यशृङ्गः वर्तते. यत्र ऋष्यशृङ्गः भवति तत्र सर्वत्रापि यदि वर्षाः न भवन्ति चेत् यदि ऋष्यशृङ्गः आगमिष्यति, वर्ष अवश्यम् आगमिष्यन्ति. सर्वम् अनुकूलं भवति. तम् आहूय पुत्रकामेष्टि यागं क्रियताम्. अवश्यम् एकः न बहवो पुत्राः भवन्ति. दशपुत्रानादेहि पतिमेकादशं कृधि इति विवाहमन्त्रः.
दशपुत्राः कति బాలకాः మమ గృహే భవేయుః ఇది చేత్ ఎంతమంది పిల్లలు ఉండాలి ఇంట్లో? ఒక తట్టలో పెట్టుకుంటే నిండిపోవాలి, అంతమంది ఉండాలి పిల్లలు. తాదృశై పుత్రైః భవితవ్యం. తదనంతరం జ్ఞాయతే एव రామాయణే ప్రసిద్ధం వర్తతే. తదనంతరం కుశः తదపి జ్ఞాయతేవ. తదనంతరం అతిథిः కుశस्य పుత్రः కుశసదృశः అతిథిः अपि महानुभावः. तदनन्तरं शुक्लपक्षः भवति, कृष्णपक्षः भवति. तदनन्तर राजानः तादृशमहानुभावाः न सन्ति. किन्तु गर्भान्धः अग्निवर्णः यस्य पुरुषार्थः केवलं तृतीयपुरुषार्थः सदा अन्तःपुरे वासः नाम सर्वेषां जीवितमपि वैराग्यं प्रबोधयति कालिदासः. तत्र इन्दुमती मरणेपि मरणं प्रकृतिस्वभावजमिति कथयति. यदा जन्मनीतं तदा भवता मरणाय सदापि बद्धेन स्थातव्यम्, आह्वानं कर्तव्यं यदि मरणम् आगमिष्यति चेत्. वैराग्यं नाम संसारः कीदृशः इति अग्निवर्णं वर्णयित्वा रघुवंश महाकाव्यस्य परिसमाप्तिं करोति. आरम्भश्लोकः कः? आरम्भश्लोकः तदेव तदेव. वागर्थाविव सम्पृक्तो वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वर इति. पार्वती परमेश्वर स्मरणेन वागर्थ ज्ञानं प्राप्त्वा तस्य सार्थक्यं महाकाव्यद्वयेन, एकेन न, कुमारसम्भवेन रघुवंशेन. पञ्चमहाकाव्यानि सन्ति, किन्तु महाकवि कालिदासप्रणीतानि द्वे. इदानीम् अहं प्रार्थये महानुभावं सर् డాక్టర్ నర్సయ్య గారు రండి, స్వాగతం మీకు. రావాలి. అത്ര ఆగత్య చెప్తారా? మీరు రండి, మీరు చెప్పండి. వద్దంటారా? చెప్పమంటారా? ఇంకా కంటిన్యూ? ఎందుకంటే మీరు కూడా మంచివాళ్ళు ఉన్నప్పుడు వాళ్ళని ఉపయోగించుకోవాలి. ధర్మపురి ఓరియంటల్ కాలేజ్ ప్రిన్సిపాల్ అలాంటి వాళ్ళు కూడా వస్తున్నారు. వచ్చినప్పుడు వాళ్ళను రమ్మనాలి, పైకి రావాలి, కొంచెం వినిపించాలి మాకు. ఎందుకంటే మంచి అస్మాకం అహోభాగ్యం. కాళిదాస విషये कालिदासः नाम साक्षात् सर्वे जानन्ति एव. कविर्दण्डी कविर्दण्डी भवभूतिस्तु पंडिता. एकवारं तत्र स्पर्धा सञ्जाता. दण्डी भवभूति कालिदासः. एतेषु तिसृषु महाकविषु कः उत्तमः, उत्तमोत्तमः कः? तदा ते उक्तवन्तः सरस्वतीमेव आहूयामि. हे सरस्वते उच्यताम्, अस्मासु त्रिषु कः उत्तमः, कः मध्यमः, कः अधमः, निर्णयं भवत्या एव क्रियताम्. तदा सरस्वती उक्तवती, कविर्दण्डी कविर्दण्डी. अयं दण्डी महाकविः दशकुमारचरितं लिखितवान् गद्यकाव्यं. सः महाकविः, कविः. अन्यः वर्तते भवभूतिः, नाटकत्रयं लिखितवान्. उत्तररामचरितं, महावीरचरितं, मालती माधव. भवभूतिस्तु पंडितः, सः विद्वान्. नाम शिष्टः अहमेव. तं कविम् अंगीकरोति सरस्वती, सरस्वती अंगीकरोति. भवभूतिं पंडितम् अंगीकरोति. मां नाम अहं न कविः न पंडितः इत्येव अभिप्रायः इति कृत्वा कोपेन कोहं रण्डे. रण्डा नाम विधवा पतिहीन इति कोपेन उक्तवान्.
तदा सा उक्तवती, हरे कालिदास, त्वमेवाहं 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 न संशयः। अरे आवयोः भेदो वर्तते वा? यदि अहं पुरुषवेषं धारयामि तदा इस् इक्वल् टु कालिदास। त्वमेवाहं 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 त्रिवारं न संशयः, सन्देहः नास्ति। नाम यदि अहं रण्डा भवामि त्वमपि इति ध्वनिः, किन्तु वास्तविकतया तुम पुंभाव सरस्वती इति सः कालिदासः सरस्वत्या स्वयं अंगीकृतः सरस्वती अवतारः इति। पुराकवीनां गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदासः अद्यापि तत्तुल्य कवेरभावात् अनामिका सार्थवती बभूव। अनामिका इति वयं कथयामः। किमर्थमिति चेत् प्रथमः इति एक कवेः नाम, द्वितीयकवि नास्ति। प्रथमः नाम कः? कालिदासः एव। अङ्गुलीं नीत्वा कः कविः? कालिदासः। तदनन्तरं नास्ति, अनामिका नाम नास्ति, एतदारभ्य इति अनामिका इति सार्थकवती तादृश नाम अन्म्याच् अद्वितीय कालिदास मल्लिनाथसूरी कथयति, व्याख्यानं कुर्वन् तेषां काव्यानि, कालिदास गिरां सारं कालिदासः सरस्वती चतुर्मुखोधव साक्षात् विदुः नान्येतु मानवः। मल्लिनाथसूरिः कथयति, कालिदासस्य सारं यत् वर्तते रघुवंश कुमारसम्भव काव्ययोः, तत् सारं ग्रहीतुं केवलं कालिदासः एव समर्थः भवति, अथवा सरस्वती समर्था भवति, वागधिष्ठात्री विद्यादेवी, अथवा तस्याः पतिः ब्रह्मा। केवलं त्रयः एव कालिदास तत्त्वं, कालिदास साहित्यसारं ज्ञातुं प्रभवन्ति। मादृशाः मानवाः न असमर्थाः इति कः कथयति? मल्लिनाथसूरिः कथयति। एषः कालिदासः कुत्र आसीत्? तस्य पितरौ, तस्य राज्यं, जन्मस्थानं, जननी जनकौ। किन्तु एकः श्लोकः नवरत्नेषु अयम् अन्यतमः इति। धन्वन्तरि क्षपणक अमरसिंह शङ्कु बेतालभट्ट घटकर्पर कालिदासाः ख्यातो वराह मिहिरः नृपते सभायां रत्नानि वै वररुचिः नवविक्रमस्य इति श्लोकः श्रूयते। विक्रमार्क सभायां नवरत्नसदृशाः कवयः आसन्, नवरत्नानि। धन्वन्तरि आयुर्वेद वैद्यकः, क्षपणकः जैनकविः, अमरसिंहः अमरकोशकर्ता बौद्धः, शङ्कु श्रीशङ्कुकपण्डितः तार्किकः तर्कपण्डितः, बेतालभट्टः नाट्याचार्यः। नाट्यं भिन्नरुचेर्जनस्य बहुधापि एकं समारोहधनम् इति। पुरुषाणां कृते ताण्डवं, स्त्रीणां कृते लास्यमिति नाट्यसम्प्रदायप्रवर्तकः बेतालभट्टः। घटकर्परः यमकचक्रवर्ती, यद्यत् कथयति तत्र यमकं भवति। मया उक्तं किल, पदानाम् आवृत्तिः यमकं भवति। विना वेङ्कटेशं ननाथो ननाथः। सदा वेङ्कटेशं स्मरामि स्मरामि, हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। पदानाम् आवृत्तिः तत्र सभङ्गतया अभङ्गतया
तादृश यमक काव्यं लिखितवान् घटकर्परः। सः प्रतिज्ञां करोति, यः कोऽपि मत्तः अधिकं सुन्दरं यमकं रचयति तस्य सकाशे अहम् एतत् घटकर्परं बొచ్చ घटकर्परम् అంటే కుండ, పగిలిన కుండ ముక్క, तं नीत्वा तस्य दासो भूत्वा आजीवनं सेवां करोमि। अस्मिन् जगति यः कोऽपि वा यमक रचनायां धुरन्धरः भवति चेत् आगम्यताम् इति घटकर्परं हस्ते नीत्वा एकैकस्य पण्डितस्य सकाशं गत्वा तम् आगच्छन्तु यमकरचना क्रियते वा। तादृशः महानुभावः यमक चक्रवर्ती घटकर्पर काव्यमित्येव। क्षिप्रं प्रसादयति संप्रति कोपितानि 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 इति यमक काव्यं। कालिदास समकालिकः अयं घटकर्परः। कालिदास विषये किं वक्तव्यं, सरस्वती एव कालिदासः। सप्तग्रन्थाः तेन लिखिताः, यद्यपि अन्ये ग्रन्थाः अपि कालिदासनाम्ना ज्योतिषग्रन्थं, मन्त्रशास्त्रग्रन्थं सर्वाणि सन्ति, किन्तु वास्तविकतया सर्वैः अङ्गीकृतं यत् कालिदासेन सप्तग्रन्थाः विलिखिताः। एते द्वे महाकाव्ये, द्वे खण्डकाव्ये। ऋतुसंहारं, संहारम् అంటే हत्या न, समाहारं। ऋतूनाम् एकस्मिन्नेव पुस्तके सर्वेषां षण्णां ऋतूनां समाहारः। अत एव भट्टनारायणेनापि तस्य नाटकस्य नामकरणं कृतं वेणीसंहारं। वेणीसंहारं नाम संहारं नाम कर्तनमिति न, त्रिवेणी संगमं गत्वा तत्र वेणी गोदा काश्यां गंगायै इति न, वेणी समाहारः। तावत्पर्यन्तं मम केशाः एवमेव भवन्ति। यदा मम शत्रुः दुर्योधनः, दुःशासनः मरणं प्राप्नुवन्ति तावत्पर्यन्तं मम केशाः एवमेव भवन्ति। संस्कारं न करोमि अहं, तदैव समाहारं करोमि इति वेणीसंहारनाटकम्। द्वे खण्डकाव्ये, द्वे महाकाव्ये, नाटकत्रयं। मालविका अग्निमित्रं, विक्रम ऊर्वशी, अभिज्ञानशाकुन्तलं। विक्रमः भूलोकवासी, ऊर्वशी स्वर्लोकवासी, तयोः समागमः। अभिज्ञानशाकुन्तलं अम्म किं करणीयम्। एतस्मिन् भारतदेशे न, विश्वे प्रपञ्चेऽस्मिन् तादृशं नाटकं नास्ति, काव्यं नास्ति। गीते शकुन्तला नाटकं दृष्ट्वा, शाकुन्तलं दृष्ट्वा सः उक्तवान्, किं वक्तव्यं शकुन्तला विषये। वासन्तं कुसुमं फलं च युगपत् ग्रीष्मस्य सर्वं च यत् यच्चान्यत् मनसो रसायनम् अतः सन्तर्पणं मोहनम्। एकीभूतमभूतपूर्वमथवा स्वर्लोक भूलोकयोः ऐश्वर्यं यदि वाञ्छसि प्रियसखे शाकुन्तलं पठ्यताम्। शाकुन्तल सदृशं नाटकमेव नास्ति। यदि तादृशम् आनन्दम् अनुभवितुम् इच्छसि चेत् हस्ते शाकुन्तलं नीयताम्। क्षुद्बाधा न भवति, पिपासा बाधा न भवति। तस्मिन् दृश्यकाव्ये निमग्नः सर्वमपि विस्मरसि। तादृशं मेस्मरैजिंग ड्रामा अभिज्ञानशाकुन्तलम्। एतानि सर्वाण्यपि मनोहराणि, तत्र सन्देहः नास्ति। यः कोऽपि कविः
प्रथममेव महाकाव्यरचनां न करोति। यः कोऽपि वाल्मीकि वा भवतु, व्यासो वा भवतु, प्रथमं स्वल्पानि देवतास्तुतिः, गुरुस्तुतिः, गंगास्तुतिः, यमुनास्तुतिः, एवम् आरम्भं कृत्वा तदनन्तरं खण्डकाव्यं विलिख्य तदनन्तरं महाकाव्यं लिखितुं प्रयत्नं करोति। अतः महाकवि कालिदासेनापि प्रप्रथमं सर्वेषु रसेष्वपि रसराजः शृङ्गारः, सर्वेषामपि सुखं प्रददाति शृङ्गारः, शान्तः यस्य कस्यापि वा सुखं प्रददाति। वीररसः केवलं युवकानामेव आनन्दं ददाति, किन्तु शृङ्गाररसः आबालवृद्ध आनन्दं प्रददाति इति रसजराज शृङ्गारं नीत्वा प्रकृतिवर्णनं करोमि अहम् इति प्रथमं ऋतुसमाहारं षड्ऋतूनां वर्णनं, तत्रापि निश्चिततया वर्णनम्, उपरि वर्णनं न। अस्यां ऋतौ एताः लताः विकसिताः भवन्ति, न केवलं लताः, पशवः कीदृशाः, मनुष्याः कीदृशाः, तेषां मानसिकभावस्थितिः कीदृशं भवति इति ग्रीष्म ऋतोः आरम्भं करोति, वसंत ऋतुना समाप्तिं करोति। षड् ऋतूनां वर्णनं किमपि न त्यक्तम्। अस्यां ऋतौ काश्मीरदेशे एतत् भवति, अस्यां ऋतौ ताम्रपर्णी केरल कन्याकुमारी पर्यन्तम् अत्र आगमिष्यति। मानवानां स्वभावः कीदृशः भवति। ग्रीष्मकाले मध्याह्ने एव निद्रां कर्तुं मानवानाम् इच्छा भवति, इच्छपि कालिदासः कथयति। पशूनामपि स्वभावं कथयति। यत्र कुत्रापि तटाकं, पल्वलं, बुरदगुण्ट दृश्यते चेत् ग्रीष्मकाले महिषाः, पशवः तत्र जले नाम सूर्यस्य आतपम् असहमानाः तत्र गच्छन्ति इति कालिदासः कथयति। निशितपरिशीलनम्, एकैकस्याः ऋतोः प्रत्येकताः काः इति समग्रतया विश्लेषणं, विवेचनं, वर्णनं, षड्ऋतूनां वर्णनं तत्र वर्तते। षट् सर्गाः सन्ति, खण्डकाव्यं तत्। तदनन्तरं तेन चिन्तितं शृङ्गारः द्विविधः, संयोगशृङ्गारः, विप्रलम्भशृङ्गारः। संयोगशृङ्गारदपि वियोगशृङ्गारः सुन्दरः भवति। संयोगशृङ्गारे नायिका नायकौ तत्रैव स्थित्वा एकः अन्यां पश्यन्, सा एतं पश्यन् आनन्दम् अनुभवतः किञ्चित् कालमेव। किन्तु वियोगशृङ्गारे 24 होराः तामेव स्मरन् तस्य मनसि एकैव भावना भवति, वियुक्तस्य केवलं नायिकायाः एव स्मरणं स्मृतिपथे वर्तते। तथैव नायिकायापि तस्याः अनुरागः परीक्षा भवति। वियोगो नाम नायिका नायिकयोः परीक्षा समयः। तादृशं वियोगशृङ्गारकथाम् इतिवृत्तं नीत्वा किं लिखितवान्? मेघसन्देशम्। कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमत्तः शापेनास्तं गमितमहिमा वर्षभोग्येन भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छायातरुषु वसतिं रामगिर्याश्रमेषु। रामगिरि, गिरिशब्दः नाम पर्वतः। मराठी भाषायां टेक्डी इति उच्यते। तदेव रामटेक् सञ्जातं। रामगिरिरेव रामटेक्। एकवर्षं यावत् तत्र पशवः न सन्ति, पक्षिणः न सन्ति, मानवाः तु एकः अपि नास्ति।
केन सह सम्भाषणं कर्तव्यं? वारं वारं तस्य पत्नी स्मृतिपथे आगमिष्यति यक्षाय। उपरि दृष्टवान्, वर्षाकालः आगतः, मेघः दृष्टः, तं मेघं दृष्ट्वा, हे मेघा, मम पत्नी मम सन्देशं दीयतां रे, दया भवति। सा मां प्रतीक्षमाणा वर्तते। यदि तस्यै सन्देशं दीयते चेत् आशाबन्धः कुसुमसदृशं प्रायशोक्यङ्गनानाम्। एतस्मिन् वियोगसमये तस्याः आशाबन्धः केवलं सन्देशेनैव भवति। अहमत्र सुखेन अस्मि इति मम सन्देशं तत्र प्राप्यतां रे मेघा इति तत्र मल्लिका पुष्पाणि नीत्वा, प्रत्यग्र कुटज पुष्पाणि हारं कृत्वा, पुष्पहारं कृत्वा, मेघाय हारं धारयित्वा, अरे मेघा, पुण्यं भवति रे, मम पत्नी मम सन्देशं प्रेष्यताम्। तदा अन्यः कथयति, मेघा तत्र गत्वा वक्तुं शक्यते वा? तस्य मुखं वर्तते वा? तदा कालिदासः कथयति, चेतना अचेतन विषयेपि कामार्था हि प्रकृतिकृपणाः चेतना चेतनेषु। एतत् चेतनं वा, एतत् मम सन्देशं नीत्वा गच्छति वा इति विवेकः अपि न भवति। केवलम् औट्पोरिङ्ग्, अन्तः या भावना वर्तते तस्याः भावनायाः आविष्कारः करणीयः इति कृत्वा, हे मेघा, त्वं कीदृशः इति मेघस्य स्तोत्रं करोति। जातं वंशे भुवनविदिते पुष्कलावर्तकानां, पुष्कलावर्तकवंशे त्वमुत्पन्नः। एतत् स्वल्पम् उपकारं क्रियतां रे। मम पत्नी तत्र वियोगेन तप्यते। 8 मासाः गताः, केवलं 4 मासाः। शेषान् मासान् गमय चतुरो लोचने मीलयित्वा। 8 मासाः यापिताः, शिष्टाः केवलं 4 मासाः। लोचन मीलनेनैव 4 मासाः गमिष्यन्ति इति कालिदासः तत्र कथयति। मेघं प्रार्थयति, हे मेघा, प्रथमं तव कृते मार्गः दातव्यः किल, नो चेत् कुत्र गमिष्यति? अत्र रामपर्वत रामगिरितः एवं रूपेण गन्तव्यं, तत्रतः उज्जयिनी गन्तव्यं। तत्र क्षिप्रा नदी वर्तते, महाकालस्य देवालयः वर्तते। सायङ्काले सर्वाश्च तत्र मङ्गलहारति सन्ध्याहारति दर्शनार्थम् आगमिष्यन्ति। तस्मिन् हारति समये भवता ध्वनिः कर्तव्या। तद अनुरूपं, हारति समये ते गानं कुर्वन्ति, तद अनुरूपं मङ्गलध्वनिः करणीया। तत्र देवालयगमनाय ये भक्ताः आगमिष्यन्ति, तत्र सोपानपङ्क्तिः समीचीनं नास्ति। यदि त्वं तत्र सोपानो भूत्वा तव उपरि ते भक्ताः पादं दत्वा तत्र गच्छन्ति, तेषाम् अनुकूलं भवति। सोपानरूपेण भवितव्यं। मङ्गलहारति समये ध्वनिः गर्जनं कर्तव्यं रे। तत्रतः आम्रकूटं गन्तव्यं, तत्र विश्रामं करणीयः। एकस्मिन् रात्रे कुत्र विश्रामः तदपि उक्त्वा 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 तदनन्तरं हिमालयपर्वतः, तत्र अलकापुरी, अस्माकं प्रभोः कुबेरस्य अलकापुरी। कीदृशी अलकापुरी? प्रपञ्चे एकैव राजधानी सौभाग्येन वर्तते, तादृशी अलकापुरी। तस्यां महाराजभवनं तत्र कुबेरः वसति। तस्य पार्श्वतः एव मम गृहं भवति। मम गृहं कथं ज्ञातुं शक्यते इति तव प्रश्नः भवेत्। मम गृहस्य उभयपार्श्वतः शङ्खं चक्रं सुदर्शन चक्रं पाञ्चजन्यशङ्खं केवलं मम गृहस्यैव भवतः, तदेव मम गृहं विद्धि। तदनन्तरं तत्र अन्तः न गन्तव्यम्, एकाकिनी मम पत्नी भवति। अतः वातायने एव स्थित्वा
गव एतत् कथयति कालिदासः गवाक्षे एव स्थित्वा भ्रातृजायारे वैनी वदिना भवति मातृतुल्या भवति तत्र बह्व्यः स्त्रियः भवेत् तासु मम पत्नी का इति तव चिन्ता भवेत् मम पत्नी का अहं सूचयामि तन्वी श्यामा शिखरी दशना पक्वबिम्बाधरोष्टि मध्ये क्षामा चकितहरिणी स्रोतसा निम्ननाभिः श्रोणीभारात् अलसगमना स्तोकनम्रास्तनाभ्यां या तत्र स्यात् युवती विषये सृष्टिराज्ये वधातु ब्रह्मणः प्रथमा सृष्टिः मम पत्नी रे मेघा प्रथम सृष्टौ अति जागरूकतया सृष्टिं करोति ब्रह्मापि बहुप्रयत्नं कृत्वा बहुप्रयासं कृत्वा मम पत्नीं निर्मितवान् सा पद्मिनी जाति स्त्री इति तस्याः वर्णनं करोति आशापाशयुक्ता मम आगमनं प्रतीक्षमाणा मम गृहे वसति तत्र मम गृहे एकः वृक्षः सन्ति वर्तते वृक्षस्य उपरि मयूरः वर्तते मम पत्नी तस्य कृते नृत्यं बोधयति रे तादृशी मम पत्नी भवति ब्रह्मणः प्रथमा सृष्टिः मम पत्नी वर्तते तस्याः सकाशं गत्वा हे मेघा भवतः पतिः क्षेमेण वर्तते 8 मासाः व्यतीताः किल केवलं 4 मासाः लोचने मीलयित्वा यापयितव्यः तदनन्तरम् अवश्यं सः आगमिष्यति इति यदि सन्देशः दीयते चेत् आशा भवति तस्याः जिजीविषा भवति अतः तस्यै कृते एतद् उच्यतामिति मेघायाः मल्लिका पुष्पहारं दत्वा मल्लिका पुष्पाणि आनीय हारं कृत्वा तस्मै मेघाय दत्वा हे मेघा भवान् उत्तमकुले सञ्जातः प्रलयकाले ये मेघाः सन्ति जातं वंशे विदितभुवने पुष्कलावर्तकानां पुष्कलावर्तकवंशे त्वमुत्पन्नः परोपकारपरायणैः त्वया भवितव्यमिति वारं वारं प्रार्थयन् गम्यतां रे पुण्यं भवति रे सा प्रतीक्षमाणा वर्तते रे आहारं न स्वीकरोति निद्रामपि त्यक्तवती तस्यै कृते यदि तव पतिः रामगिरौ वर्तते क्षेमेण वर्तते केवलं 8 मासाः व्यतीताः 4 मासैरेव आगम्यते इति सन्देशः दीयते चेत् सा सन्तुष्टा भवति जिजीविषा भवति तस्याः इति मेघं प्रार्थयति मेघः अपि तेनैव मार्गेण अलकापुरीं गत्वा यक्षस्य गृहं वातायने स्थित्वा अन्तः न गन्तव्यमिति तेन उक्तम् भ्रातृजाया सा एकाकिनी तत्र ध्वनिं करोति इति मङ्गलाशासनेन मेघसन्देशं नाम प्रथमं खण्डकाव्यरचनया यः कोऽपि कविः प्रथमं महाकाव्यं न लेखय यः कोऽपि वा कविः प्रथममेव महाकाव्यरचनां न करोति प्रथमम् अल्पानि देवतास्तुतिपराणि गुरुस्तुतिपराणि गङ्गास्तुतिपराणि लिखित्वा तदनन्तरं यदा तत्र तस्य परिपक्वता भवति पाण्डित्यं भवति व्युत्पत्तिः भवति नैपुण्यं भवति प्रतिभा व्युत्पत्ति अभ्यासः यदा 3 शक्तयः आगमिष्यन्ति सरस्वत्याः अनुग्रहः भवति तदा महाकाव्यं कर्तुं महाकवि कालिदासोऽपि प्रथमं ऋतुसमाहारं मेघसन्देशं लिखित्वा तदनन्तरं मालविकाग्निमित्रम् आरम्भं कृतवान् शृङ्गारनाटकः मालविका नायिका अग्निमित्रः नायकः समकालिकः राजा तस्मिन् काले कालिदासः आसीत् सर्वं नेत्रेण दृष्टं यदा वाल्मीकिना दृष्ट्वा राम समकालिकः वाल्मीकि यद्यद् दृष्टं तत्तद् लिखितवान्
व्यासः अपि पाण्डवधर्मराजसमकालिकः तद् दृष्ट्वैव लिखितवान्। तथैव कालिदासोऽपि शुङ्गवंशराजः अग्निमित्रः तस्य राजधान्यामासीत् यद्य सञ्जातं रसराजं शृङ्गारं नीत्वा मालविका अग्निमित्रं पंच अंक सहितं नाटकं लिखितवान्। तदनन्तरं विक्रमोर्वशीयं शृङ्गाररसः पुरूरवराजा चंद्रवंशीय राजा पुरूरवः अप्सरा ऊर्वशी तयोः समागमः तस्याः वर्णनमपि किं करोति सः कथयति एषा ब्रह्मा एतादृशीं सुन्दरीं निर्मातुं न प्रभवति, समर्थः न भवति। अस्याः निर्माणसमये चतुर्मुख ब्रह्मा विरामं नीत्वा यत्र कुत्रापि गतवान्। तस्मिन् समये कः ब्रह्मा सञ्जातः? अस्याः सर्गविधौ अस्याः ऊर्वश्याः निर्माणसमये प्रजापतिरभूत् चन्द्रोऽनुकान्तिप्रदः। चन्द्रः ब्रह्मा भवेत् तस्मिन् काले, नो चेत् एतेन ब्रह्मणा एतादृशीं सुन्दरीं निर्माणं कर्तुं शक्यते वा? अस्याः सर्गविधौ प्रजापतिरभूत् चन्द्रोऽनुकान्तिप्रदः अथवा शृङ्गारैकरसः स्वयं नु मदनः। मन्मथः ब्रह्मा भूत्वा एतां निर्मितवान्। शृङ्गारैकरसः स्वयं नु मदनः मासो नु पुष्पाकरः अथवा वसन्तः ब्रह्मा भूत्वा एतां निर्मितवान्। वेदाभ्यासजडः कथं नु कुशलव्यावृत्त कौतूहलः निर्मातुं प्रभवेत् मनोहरमिदं रूपं पुराणो मुनिः। पुराणो मुनिः नरनारायण सदृशः तादृशः नारायणः ऊरु स्पर्शानन्तरम् ऊरु ताडनानन्तरं सा आगता इति कथां कथयन्ति। तादृश नारायण मुनिः एतादृशीं सुन्दरीं निर्मातुं प्रभवति वा? न। चन्द्रः भवेत्, नो चेत् मन्मथः भवेत्, नो चेत् वसन्तः भवेत् एतादृश सुन्दरी निर्माणे समर्थः इति। तयोः समागमः तदनन्तरं सः नायिका द्वावपि गच्छतः एषः चञ्चलः नायकः तत्र एकां युवतीं पश्यति। अहम् अत्र वसामि, मां त्यक्त्वा अन्यां पश्यति वा अयं मूर्खः इति कृत्वा कोपाविष्टः सा सर्पैव नागिनी इव, नाम तत्र विवेकः न भवति, कुत्र गन्तव्यम् इति नास्ति। गच्छति तत्र कुमारवनम् इति वर्तते। कुमारस्वामी तत्र एकं शिलापट्टकमेव स्थापितवान्। अहमत्र तपः करोमि, या कापि वा स्त्री अस्मिन् वने आगमिष्यति चेत् सा वृक्षः भवति इति अधिकं पट्टिकां लिखित्वा तत्र तपः करोति कुमारस्वामी। एषः कोपेन अन्धः भवति। तस्य माता नास्ति, पिता नास्ति, गुरुर्नास्ति। कोपेन यत्किमपि वा कर्तुं तस्य विवेकः बुद्धिरेव न भवति। अत एव एषापि तत्र कुमारवनं प्रविश्य लतारूपेण परिणता। एषः सर्वत्र भ्रमणं कुर्वन् यः पक्षिः वर्तते तां पक्षिणं पृच्छति, दृष्टा वा मम ऊर्वशी? अरे पक्षी पश्यति वा? नदी पृच्छति, हे नदी तव तरङ्गाः इव तस्याः केशाः सन्ति, अतः तादृशी मम पत्नी त्वया दृष्टा वा?
పశుం పృచ్చతి, పక్షిణం పృచ్చతి, వృక్షం పృచ్చతి, లతాం పృచ్చతి, పర్వతం పృచ్చతి, సముద్ర సర్వత్ర పృచ్చతి ఏకైకమేవ ఊర్వశి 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 ఇది తపః కుర్వన్ సంయోగమణిం ప్రాప్య యదా లతాం ఆలింగతి ఊర్వశి సంజాత ఇది అత్యద్భుత కల్పనం. శృంగార రసరాజ పరిపూర్ణనం విక్రమోర్వశీయం లిఖితవాన్. తదా చింతితం యత్కిమపి లేఖనీయం సమీచీనం లేఖనీయం నామ వయః పరివర్తనం సంజాతం. యువకస్థానే శృంగారः ఇదాनीं కించిత్ శరీరస్య పటుత్వమపి అల్పం సంజాతం. తదా చింతితవాన్ ప్రపంచ మాతాపితరौ పార్వతీ పరమేశ్వరौ కథయోः కథాం లిఖామి ఇతి ఆరంభం కృతవాన్. వాగర్థావివ సంపృక్తౌ వాగర్థ ప్రతిపత్తయే జగతః పితరౌ వందే పార్వతీ పరమేశ్వరౌ కుమార సంభవమితి నామకరణం కృతం. యదా పార్వత్యాः వర్ణనమాగతం సः భక్తः ఇతి విస్మృతవాన్. కవిः ఆవిర్భూతం. కవిः ఇత్యేవ చింతితవాన్. అరే లోకమాత లోకజనని తస్యాः కీదృశం వర్ణన ఇది నాస్తి. నాయిక తస్య కృతే సా నాయిక. అన్యేషాం కృతే మాతా భవతు మమ కృతే తు సా నాయికా ఏవ ఇతి. నఖశిఖ పర్యంత వర్ణనం 32 శ్లోకైః. పార్వత్యాः నఖः ఏవం వర్తతే, పాదः ఏవం వర్తతే, జంఘः ఏవం వర్తతే, ఊరు ఏవం వర్తతే, మధ్యభాగः ఏవం వర్తతే, ముఖమేవం వర్తతే, కేశాः ఏవం సంతి ఇది నఖశిఖ పర్యంత వర్ణనం పార్వత్యాः వర్ణనం. ఇది మహాకావ్యం. తత్ హిమవత్ వర్ణనాత్ ఆరభ్య పార్వత్యాः వర్ణనం సమీచీనతయా పార్వతీ పరమేశ్వర భక్తः. అష్టసు సర్గేషు పార్వతీ పరమేశ్వరయోః వివాహ పర్యంతం అనేన లిఖితమితి. తదనంతర కథ అన్యేన కృత ఇది విమర్శకానాం అభిప్రాయः. కిమర్థమిచ్చేత్ సా లోకజనని కింటు అయం నాయికావేవ. పరమేశ్వరः పరమేశ్వరः न तस्य कृते नायकः, पार्वती माता न नायिका इति नायिकानायकयोः शृङ्गारवर्णनं सर्वमपि विलिखितवान् तत्र. तदा इदानीं वृद्धः सञ्जातः. तादृशचिन्तनमेव नास्ति. अनुभवः आगतः. जीवनं नाम किं तदा आरम्भं कृतवान् रघुवंशमहाकाव्यं सैमल्टेनियस्लि अभिज्ञानशाकुन्तलं. यद्यपि शृङ्गारः वर्तते किन्तु तत्र परिपक्वशृङ्गारः, मर्यादितशृङ्गारः. यदि అని అంటారు. మీరు చూడలేదు, నేను చూడలేదు, ఏదో వచ్చిందా రాదో తెలియదు, మనమైతే చూడలేదు. కానీ జనరల్గా కవులకు ఏంటంటే సరస్వతిని ఆరాధిస్తూ ఉంటే, సరస్వతి ఆరాధన పైకి యాక్టివ్గా ఉన్నాడు కాబట్టి ఏ రోగాలు రావు. ఇప్పటికీ అదే ధ్యాస కదా. ఏదో రాస్తూ ఏదో ఒకటి వ్యాసంగం ఉంటే శరీరం గట్టిగా ఉంటుంది, ఏమీ లేకపోతేనే ప్రాబ్లమ్స్ వస్తాయి. కాబట్టి ఆయనకు అలాంటిది రాకూడదనే. ఎందుకంటే ఎప్పటికీ సరస్వతీదేవి తప్పితే అతనికి ఇక వేరే ధ్యాసనే లేదు. ఇదే పని. ఇక చివరి అంకానికి వచ్చేసాడు. వార్ధక్యం వచ్చేసింది. అది తప్పదు, ప్రకృతి. ఏతద్దు ప్రకృతి నియమ కదా. బాల్యం, కౌమారం, యవ్వనం, వార్ధక్యం. ఇది 1 by 1 పోవలసిందే అంతే కదా. ఇప్పుడు కిమపి సమాజాయ హితకరం మయా లేఖనీయం. ఇంతవరకేమో ఏదో తనకు దోచింది రాసుకుంటూ పోయాడు. కానీ ఇప్పుడు యత్స పఠనేన జనాః వివేకవంతః భవేత్, విద్వాంసः భవేత్, పుణ్యశీలः భవేత్. ఇది ఏకహస్తేన రఘువంశः, అన్యేన హస్తేన అభిజ్ఞానం. 19 सर्गाः. आदर्शवादः. रघुमहाराजः वा, दिलीपो वा, अजमहाराजो वा, रघुमा कीदृशाः ते महानुभावः, दशरथो वा,
तस्य दशरथविषयेपि एकं कथयति। श्रवणकुमारः हत्यां कृतवान्, शब्दवेदी विद्यं जानाति इति। रात्रौ तत्र गजः जलं पिबति इति श्रुत्वा गजं मारयितुं बाणं त्यक्तवान्। तदा सः कालिदासः कथयति, युद्धाद् अन्यत्र गजस्य हत्या न करणीया इति धर्मशास्त्रम्। किमर्थं दशरथेन गज इति कृत्वा गजहत्या किमर्थं कृतं? धर्मशास्त्रं लिखति गजहननं केवलं युद्धे एव, किन्तु रात्रौ किमर्थम् अयं कृतवान् मूर्खः? नाम सः कथयति, समर्थयति, तस्य विवेकः नास्ति। एवमपि कथयति, गजमिति मत्वा ऋषिकुमारस्य हननं तदन्यत्, गजहननमपि रात्रौ न करणीयं, तदपि कृतं, धर्मशास्त्रविरुद्धमेतत्। किन्तु तस्य यदा आपदः सम्भवन्ति तस्य बुद्धिः कर्म न करोति, अत एव दशरथः तत्र कृतवान् इत्यपि गजहत्यामपि न कर्तव्यमिति सः कथयति। तादृशं धर्मबोधकं, धर्मं धर्मं धर्मं। शकुन्तलायाः उपरि नीतवान् शकुन्तला नाम, किन्तु अन्ते कण्वाश्रमतः कश्यप आश्रमवर्णनं, तत्र कीदृशी सा पवित्रवती सञ्जाता इति तयोः समागमेन, तदैव अग्निवर्णनवर्णनेन, नाम लोकम् एतादृशमेव उत्तमगत्यै प्रयतनीयमिति सन्देशं ददन् स्वस्य लेखिन्याः अपि तदेव जीवितस्यापि विरामं दत्तवान् सरस्वती अवतारः महाकवि कालिदासः। पुनः आगामि शुक्रवासरे पुनः मिलामः। ओम सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्ति शान्ति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। सर